शुक्लाम्बरधरं विष्णुं शिशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत् अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते ॐ श्रीगुरुभ्यों नमः नारायणीस्तुती ॐषिरुवाच देव्या हते तत्र महासुरेन्द्रे सेन्द्राः सुरावह्निपुरोगमास्ताम् कात्यायनीं द्विकाशिवक्राब्जविकासिताशाः देवी प्रसन्नार्तिहरे प्रसीद प्रसीदविश्वेश्वरी प्रसीद पाहि विश्वं त्वमीश्वरी चराचरस्य आधारभूता जगतस्त्वमेक महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैत दाप्यायते कृत्स्नमरङ्घ्यवीर्यैः त्वं वैष्णवीं शक्तिरनन्तवीर्य विश्वस्य बीजं परमासिमाय सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुविमुक्तिहेतुः विद्याः समस्तास्तव देवि वेदाः त्रयह समस्ताह सकला जगत्सु त्वयेकया पूरितममभयैतत कातेस्तुतिहि स्तम्य परापरुक्तिहि सर्वभूता यदा देवी भुक्ति मुक्तिप्रदायनी त्वंस्तुतास्तुत एकाव भवन्तु परमोक्तयः सर्वस्य बुद्धि जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्यौ परतौ सिक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्रैम्बके गौरी नारायणि नमोऽस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनार्ता परित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तुते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्बक्षरिके देवि ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ತ್ರಿಶೂಲಚಂದ್ರಾಹಿಧರೆ ಮಹಾವೃಷವಾಹಿ ಮಹೇಶ್ವರೀಶ್ವೇಣ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ಮಯೂರ ಕುಕ್ಕುಟವ್ರ ಮಹಾಶಕ್ತಿಧರೆ ನಘೇ ಕೌಮೂಪಸಂಸ್ಥೇ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ಶಂಕಚಕ್ರಗದಾಚಾರಂಗ ಗೃಹೀತ ಪರಮೆ ಪ್ರಸೀದೈಷವೀಪ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ಗೃಹೀತ್ರಮಹಕ್ರೆ ದಂಶ್ರೋದ್ರತವಸುಂಧರೆ ವರಹಿಣೀ ಶಿವೆ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ನೃಸಿಂಹೇಣೋಗ್ರೇಣ ಹಂ ದೈನ್ಕೃತೈಲೋಕ್ಯ ಸಹಿತೆ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ಕಿರೀಟಿ ನಿಮಾವಜ್ರೆ ಸಹಸ್ರನಯನೋಜ್ಜಲೇ ವೃತಪ್ರಾಣಹರೆ ಚೇಂದ್ರಿ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ಶಿವದೂತೀಸ್ವೇಣೈತ್ಯಮಹಾಬಲೇ ಘೋರ ಮಹಾರವೆ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ದಂಷ್ಟ್ರಾಕರಾಳಮದೇ ಶಿರೋಮಾಲಾ ವಿಭೂಷಣೆ ಚಾಮುಂಡೇ ಮದನೆ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ಲಕ್ಷ್ಮೀಲೇ ಮಹಾ श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रिमहामाये नारायणि नमोऽस्तुते मेधे वरे भूतिभाभ्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तु एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनि नमोऽस्तु ते ज्वालाकरालमृत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतिर्भद्रकाणि नमोऽस्तु ते हिनस्ति दैत्यतेजांसि स्वसेनापूर्यया जगत् सा घण्टा पातु नो देवी

एततकृतम यत्कदनं त्वयाद्य धर्मविशां देवी महासुराणां रूपेण निरर्केर् बहुधात्ममूर्तिम कृत्वा अंबिकेत प्रकटोती विवेकदीपे शाद्येषु वाक्येषु चकात्वदन्या ममत्वगर्तते महान्धकारे विभ्रामयतेत

विश्वास रयाये तवे भक्ति नम्रा देवी प्रसाद परिपालयानो रिभी तेर निच्छम यदा सुरवधा धधुने वसत्या पापा निसर्व जगतां प्रसेमं न्यास वत्पाता पाग जनितां चमहो पसरगान प्रणतानां प्रसिद्धतम देवी विश्वातिहारिनी त्रयिलोक्यवासीना मिट्जे लोकानां वरदा भव देव्युवाच वरदाहं सुरगण वरं यन्मनसेच्छद तं वृणध्वं प्रयच्छामि जगतामुपकारकं देवाऊचुः सर्वबाधाप्रशमनं त्रैलोक्यस्य अखिलेश्वरे एवमेव त्वया कार्या मस्मै द्वैरिविनाशिनम् देव्युवाच वैवस्वतेन्तरे प्राप्ति अष्टाविंशति मे युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्येते महासुरौ नन्दोपगृहे जाता यशोदा गर्भसम्भव ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनि पुनरश्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांश्च दानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्रान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमिकुसुमोपमाः ततो मां देवता स्वर्गे मत्स्यलोके च मानव स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षक्य मना वृष्या मनम मुनि संस्तुता भूमौ संभविष्याम्ययो निज ततस्सितेन ने, नेत्राणं निरीक्षश्याम्यहं मुनीन् कीर्तियिष्यन्ति मनुजाः शतामीक्षति मां ततः ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराशाखैरावृष्ट्यै प्राणधारकैः शाकाम्भरीति विख्यातिं तथा यस्याम्यहं भुवि तत्रैव च भदिष्यामि दुर्गमाख्यां महासुरां दुर्गादेवीति विख्यातां तस्मै नामा भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले

कृत्वा सङ्ख्येयषट्पदं त्रैलोक्यस्य हितार्धाय वधिष्यामि महासुरं भ्रामरीति च मां लोका स्थधान्ति सर्वतः इत्थं यदा यदा बाधा धानवोक्ता भविष्यति तथा तथावतीर्याहं करिष्याम्यरिसंक्षयम् ओ इति श्री मार्कण्डेयपुराणे सावर्णिके मन्मन्तरे देवीमहात्म्ये नारायणीस्तुतिनाम एकादशोऽध्यायः सम्पूर्णः